तन्नुपातोपयुक्तुवात् भेषजं तन्माता पृथिवी तत्पिता देवः तद्ग्रावाणः सोमसुतो मयो भुवसि दताशतं हृदया इवं मातमीशानं जगतस्तु तत्पतिं जियञ्जिन्महुषे हूमहे वयं मा पूकानो यथा वेदसां सर्वे पायुरभा स्वसये स्वसिनेन्द्रो प्रसन्नवाः स्वसिनः पूषा विश्ववेदाः स्वजनचारचो हरिसदेवी स्वस्तिनो बृहस्पतिर्दधातु बृहदस्वामरुतः पृष्टिमातरः शुभय्यपानोऽभ्युदधे कुशग्मयः निर्युवा मनवः सूरतससो विषेणो देवा अवशागमन्निः भद्रं तणैभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैः देवहितं यदायुः शतमिन्न शरदो आन्ति देवा यत्र न जग्राज्यरसन्तनूनं पुत्रासो यत्र पितरो भवन्ति मानो मध्यायैरिकतारुर्गन्धोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता च पिता च पुत्राः विश्वे देवा अदितिः पञ्चजनादितिर्जातमदितिर्जनिकम् देवः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिविश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जता समीयते ततो नो अभयं पुरुषन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरतानि परासुभ्य भद्रां तन्नाशो नमस्करोमि। ॐ भूर्भुवः श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सत्यपुरन्द्राभ्यां नमः। मातृपितृगुरुचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। एतत्स्थानदेवताभ्यो नमः। भूर्भुवः श्री सीतारामचरणकमलेभ्यो नमः। भूर्भुवः श्री शान्तिस्था शिवाय नमः। ॐ भूर्भुवः सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो गणभ्यो नमः। सर्वेभ्यो वैष्णव्यो नमः। सिद्धपुत्र श्रीमन्महागणाधिपतये नमः। गौरी मैया गणेश जी का ध्यान कीजिए। सोमुखाशैकदन्तैकपिलोकधिकाणकालम्बोदरस्य विघ्नाशो विनायिका धूम्रकेतुगणाध्यक्षो भालचन्द्रो गजाननद्वात्सैतान्नामान्यापदेशु विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नतः शुक्लां भद्रं देवं सर्वाणं चतुर्भुजं कृष्णवन्तं ध्यायतर्विघ्नोक्षान्ते विश्वासिद्ध्यर्थं पूजितो या सुरासुरै सर्वैः तस्मै गणाधिपतये नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वे सर्वकार्येषु प्रियस्त्री भुवनेश्वरा देवादिसन्नदासन्ते ब्रह्मेशां जनार्दनः। देशे संवादं ब्रह्मं नटपाणिं भैरवं वन्दे काशी गुहां गङ्गां भवानी मणिकर्णिकां भद्रपुत्रमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरां सरस्वतीं प्रणम्यादौ सर्वकामार्थसिद्धये त्रिवेणी माधवं सोमं भरद्वाजं शिवास्मिं वन्दे अक्षरपंचेशं प्रयागं तीर्थनायकं जन्मभूमिं हनुमन्तं नागेशं सर्वं तथा लक्ष्मणकीर्तिं च वन्दे हाटकमन्धरं अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। तस्मै श्रीगुरुवे नमः। शांति शांति शांतिर्भवतु सर्वारिष्ट शांतिर्भवतु। वहीं गणेश जी के सामने रख दीजिए।